प्रिय भक्तों नमस्कार। धनतेरस के दिन भगवान धन्वंतरी की पूजा की जाती है। भगवान धन्वंतरी को भगवान विष्णु का अंश माना जाता है। उनके हाथों में अमृत कलश है। वे रोगों से रक्षा करने वाले, दरिद्रता दूर करने वाले देवता के रूप में पूजे जाते हैं। धनतेरस के दिन जो कोई मनुष्य श्रद्धा भाव से भगवान धन्वंतरी का यह पावन स्तोत्र श्रवण करता है, उसके जीवन में धन धान्य सुख संपत्ति मान पद प्रतिष्ठा ऐश्वर्य उसे प्राप्त होता है। तो आइए श्रद्धा और भाव से इस पावन स्तोत्र को श्रवण करें। ओम नमो भगवते धन्वंतरये अमृत कलश हस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। चंद्राघकांतिममृतोरुकरैर्जगन्ति संजीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च संदधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्ति भ्रूमध्यगाश्च तत एव च तानुसंस्थात् हार्दाच्चनाभिसदनां दधरस्थिताच्च ध्यात्वा विपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्माद विभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्येव हस्ततलगं स्वमृतं स्रवन्तं एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपेति मनसा यदि भक्तिनम्रः दीर्घपीवरदोर्दण्डः कम्बुग्रीवो रुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशाससंभवः धन्वन्तरिरितख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोभीष्टसिद्धये। ओम नमो भगवते धन्वंतरये अमृतकलशहस्ताय सर्वामय विनाशाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। धन्वंतरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आश्रुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्षणः। अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। धन धन्वन्तरये नमः धन धन्वन्तरये नमः धन धन्वन्तरये नमः। ओम नमो भगवते धन्वन्तरये अमृत कलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। चंद्राघकांतिममृतोरुकरैर्जगन्ति संजीवयन्तममितात्मसुखं परेशं
ज्ञानं सुधा कलशमेव च संदधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाश्च तत एव च तानुसंस्थात् हार्दाच्चनाभिसदनां दधरस्थिताच्च ध्यात्वा विपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमाप्यते स्म नित्यं ध्यात्येव हस्ततलगं स्वमृतं स्रवन्तं एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपेति मनसा यदि भक्तिनम्रः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशाससम्भवः धन्वन्तरितख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोभीष्टसिद्धये। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आश्रुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्षणः। अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। धन धन्वन्तरये नमः धन धन्वन्तरये नमः धन धन्वन्तरये नमः। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। चन्द्राघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च संदधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाश्च तत एव च तानुसंस्थात् हार्दाच्चनाभिसदनां दधरस्थिताच्च ध्यात्वा विपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमाप्यते स्म नित्यं ध्यात्येव हस्ततलगं स्वमृतं स्रवन्तं
एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपेति मनसा यदि भक्तिनम्रः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशाससंभवः धन्वन्तरितख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोभीष्टसिद्धये। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आश्रुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्षणः। अच्युतानन्त गोविन्द विष्णो नारायणामृता रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। धन धन्वन्तरये नमः धन धन्वन्तरये नमः धन धन्वन्तरये नमः। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। चन्द्रघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाश्च तत एव च तानुसंस्थात् हार्दाच्चनाभिसदनां दधरस्थिताच्च ध्यात्वा विपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमाप्यते स्म नित्यं ध्यात्येव हस्ततलगं स्वमृतं स्रवन्तं एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपेति मनसा यदि भक्तिनम्रः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशाससंभवः धन्वन्तरितख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत्
साधकोभीष्टसिद्धये। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आश्रुहन्ति। यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके। क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्षणः। अच्युतानन्त गोविन्द विष्णो नारायणामृता रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। धन धन्वन्तरये नमः धन धन्वन्तरये नमः धन धन्वन्तरये नमः। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। चन्द्राघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं। ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं। मूर्ध्नि स्थितादमुत एव सुधां स्रवन्ति भ्रूमध्यगाश्च तत एव च तानुसंस्थात्। हार्दाच्चनाभिसदनां दधरस्थिताच्च ध्यात्वा विपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगो यमाशु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमाप्यते स्म नित्यं। ध्यात्येव हस्ततलगं स्वमृतं स्रवन्तं एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः। पापादपेति मनसा यदि भक्तिनम्रः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः। अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशाससंभवः। धन्वन्तरिरितख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोभीष्टसिद्धये। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आश्रुहन्ति। यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके। क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः।
अयं मे हस्तो भगवान अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्षणः। अच्युतानंत गोविंद विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। धन धन्वन्तरये नमः धन धन्वन्तरये नमः धन धन्वन्तरये नमः। ओम नमो भगवते धन्वन्तरये अमृत कलश हस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। चंद्रघकान्तिममृतोरुकरैर्जगन्ति संजीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च संदधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्ति भ्रूमध्यगाश्च तत एव च तानुसंस्थात् हार्दाच्चनाभिसदनां दधरस्थिताच्च ध्यात्वा विपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणी योगो यमाशु विनिहन्ति सुखं च दद्यात्। उन्माद विभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्येव हस्ततलगं स्वमृतं स्रवन्तं एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपेति मनसा यदि भक्तिनम्रः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशाससंभवः धन्वन्तरितख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोभीष्टसिद्धये। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आश्रुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्षणः। अच्युतानंत गोविंद विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। धन धन्वन्तरये नमः धन धन्वन्तरये नमः धन धन्वन्तरये नमः। ओम नमो भगवते धन्वन्तरये अमृत कलश हस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। चंद्रघकान्तिममृतोरुकरैर्जगन्ति संजीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च संदधानं
शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाश्च तत एव च तानुसंस्थात् हार्दाच्चनाभिसदनां दधरस्थिताच्च ध्यात्वा विपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमाप्यते स्म नित्यं ध्यात्येव हस्ततलगं स्वमृतं स्रवन्तं एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपेति मनसा यदि भक्तिनम्रः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशाससम्भवः धन्वन्तरितख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोभीष्टसिद्धये। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आश्रुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्षणः। अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। धन धन्वन्तरये नमः धन धन्वन्तरये नमः धन धन्वन्तरये नमः। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। चन्द्रघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाश्च तत एव च तानुसंस्थात् हार्दाच्चनाभिसदनां दधरस्थिताच्च ध्यात्वा विपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमाप्यते स्म नित्यं ध्यात्येव हस्ततलगं स्वमृतं स्रवन्तं एवं स यस्य शिरसि स्वकरं निधाय
आवर्तयेन्मनुमिमं स च वीतरोगः पापादपेति मनसा यदि भक्तिनम्रः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशाससंभवः धन्वन्तरितख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोभीष्टसिद्धये। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आश्रुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्षणः। अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। धन धन्वन्तरये नमः धन धन्वन्तरये नमः धन धन्वन्तरये नमः। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। चन्द्रघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्ति भ्रूमध्यगाश्च तत एव च तानुसंस्थात् हार्दाच्चनाभिसदनां दधरस्थिताच्च ध्यात्वा विपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्माद विभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्येव हस्ततलगं स्वमृतं स्रवन्तं एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपेति मनसा यदि भक्तिनम्रः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशाससंभवः धन्वन्तरितख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोभीष्टसिद्धये।
ओम नमो भगवते धन्वंतरये अमृतकलशहस्ताय सर्वामय विनाशाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। धन्वंतरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आश्रुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्षणः। अच्युतानन्त गोविन्द विष्णो नारायणामृता रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। धन धन्वन्तरये नमः धन धन्वन्तरये नमः धन धन्वन्तरये नमः। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। चन्द्रघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्ति भ्रूमध्यगाश्च तत एव च तानुसंस्थात् हार्दाच्चनाभिसदनां दधरस्थिताच्च ध्यात्वा विपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्माद विभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्येव हस्ततलगं स्वमृतं स्रवन्तं एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपेति मनसा यदि भक्तिनम्रः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशाससंभवः धन्वन्तरिरितख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोभीष्टसिद्धये। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आश्रुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान्
अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्षणः। अच्युतानंत गोविंद विष्णो नारायणामृत रोगान् मे नाशया शेषान् आशु धन्वन्तरे हरे। धन धन्वन्तरये नमः, धन धन्वन्तरये नमः, धन धन्वन्तरये नमः। ओम नमो भगवते धन्वन्तरये अमृत कलश हस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। चंद्रघकान्तिममृतोरुकरैर्जगन्ति संजीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च संदधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्ति भ्रूमध्यगाश्च तत एव च तानुसंस्थात् हार्दाच्चनाभिसदनां दधरस्थिताच्च ध्यात्वा विपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्माद विभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्येव हस्ततलगं स्वमृतं स्रवन्तं एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपेति मनसा यदि भक्तिनम्रः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशाससंभवः धन्वन्तरितख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोभीष्टसिद्धये। ओम नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आश्रुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्षणः। अच्युतानंत गोविंद विष्णो नारायणामृत रोगान् मे नाशया शेषान् आशु धन्वन्तरे हरे। धन धन्वन्तरये नमः, धन धन्वन्तरये नमः, धन धन्वन्तरये नमः।